श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देवे च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। अष्टादशः सर्गः। अष्टादशः सर्गः। रावणागमनम् रावणागमनम् तथा विप्रेक्षमाणस्य वनं पुष्पितपादपम् तथा विप्रेक्षमाणस्य वनं पुष्पितपादपं विचिन्वतश्च वैदेही किञ्चिच्छेषा निशाभवत् विचिन्वतश्च वैदेही किञ्चिच्छेषा निशाभवत् तथा विप्रेक्षमाणस्य वनं पुष्पितपादपम् विचिन्वतश्च वैदेही किञ्चिच्छेषा निशाभवत्। षडङ्गवेदविदुषां क्रतुप्रवरयाजिनां षडङ्गवेदविदुषां क्रतुप्रवरयाजिनां शुश्राव ब्रह्मघोषांश्च विरात्रे ब्रह्मरक्षसां शुश्राव ब्रह्मघोषांश्च विरात्रे ब्रह्मरक्षसां षडङ्गवेदविदुषां क्रतुप्रवरयाजिनां शुश्राव ब्रह्मघोषांश्च विरात्रे ब्रह्मरक्षसाम्। अथ मङ्गलवादित्रैः शब्दैः श्रोत्रमनोहरैः अथ मङ्गलवादित्रैः शब्दैः श्रोत्रमनोहरैः प्राबुध्यत महाबाहुः दशग्रीवो महाबलः प्राबुध्यत महाबाहुः दशग्रीवो महाबलः अथ मङ्गलवादित्रैः शब्दैः श्रोत्रमनोहरैः प्राबुध्यत महाबाहुः दशग्रीवो महाबलः विबुध्यतु यथा कालम् राक्षसेन्द्रः प्रतापवान् विबुध्यतु यथा कालम् राक्षसेन्द्रः प्रतापवान् स्रस्तमाल्याम्बरधरः वैदेही मन्मचिन्तयत् स्रस्तमाल्याम्बरधरः वैदेही मन्मचिन्तयत् विबुध्यतु यथा कालम् राक्षसेन्द्र प्रतापवान् स्रस्तमाल्याम्बरधरः
वैदेहीमन्वचिन्तयत् वृषं नियुक्तस्तस्यां च वृषं नियुक्तस्तस्यां च मदनेन मदोत्कटः मदनेन मदोत्कटः वृषं नियुक्तस्तस्यां च वृषं नियुक्तस्तस्यां च मदनेन मदोत्कटः मदनेन मदोत्कटः न सतं राक्षसः कामं न सतं राक्षसं कामं शशाकात्मनि गूहितुं शशाकात्मनि गूहितुम् न सतं राक्षसः कामं न सतं राक्षसः कामं शशाकात्मनि गूहितुं शशाकात्मनि गूहितुम् वृषं नियुक्तस्तस्यां च मदनेन मदोत्कटः न सतं राक्षसः कामं शशाकात्मनि गूहितुम् स सर्वाभरणैर्युक्तः स सर्वाभरणैर्युक्तः बिभ्रच्छ्रियमनुत्तमा बिभ्रच्छ्रियमनुत्तमा स सर्वाभरणैर्युक्तः स सर्वाभरणैर्युक्तः बिभ्रच्छ्रियमनुत्तमा बिभ्रच्छ्रियमनुत्तमाम् तां नगैर्बहुभिर्जुष्टाम् तां नगैर्बहुभिर्जुष्टाम् सर्वपुष्पफलोपगैः सर्वपुष्पफलोपगैः तां नगैर्बहुभिर्जुष्टाम् तां नगैर्बहुभिर्जुष्टाम् सर्वपुष्पफलोपगैः सर्वपुष्पफलोपगैः स सर्वाभरणैर्युक्तः बिभ्रच्छ्रियमनुत्तमाम् तां नगैर्बहुभिर्जुष्टाम् सर्वपुष्पफलोपगैः वृतां पुष्करिणीभिश्च वृतां पुष्करिणीभिश्च नानापुष्पोपशोभिताम् नानापुष्पोपशोभिताम् वृतां पुष्करिणीभिश्च वृतां पुष्करिणीभिश्च नानापुष्पोपशोभिताम् नानापुष्पोपशोभिताम् सदा मदैश्च विहगैः सदा मदैश्च विहगैः विचित्रां परमाद्भुतैः विचित्रां परमाद्भुतैः सदा मदैश्च विहगैः सदा मदैश्च विहगैः विचित्रां परमाद्भुतैः विचित्रां परमाद्भुतैः वृतां पुष्करिणीभिश्च नानापुष्पोपशोभिताम् सदा मदैश्च विहगैः विचित्रां परमाद्भुतैः ईहा मृगैश्च विविधैः ईहा मृगैश्च विविधैः जुष्टां दृष्टिमनोहरैः जुष्टां दृष्टिमनोहरैः ईहा मृगैश्च विविधैः ईहा मृगैश्च विविधैः जुष्टां दृष्टिमनोहरैः जुष्टां दृष्टिमनोहरैः वीथि सम्प्रेक्ष्यमाणश्च वीथि सम्प्रेक्ष्यमाणश्च मणिकाञ्चनतोरणाः मणिकाञ्चनतोरणाः वीथि सम्प्रेक्ष्यमाणश्च वीथि सम्प्रेक्ष्यमाणश्च मणिकाञ्चनतोरणाः मणिकाञ्चनतोरणाः ईहा मृगैश्च विविधैः जुष्टां दृष्टिमनोहरैः वीथि सम्प्रेक्ष्यमाणश्च मणिकाञ्चनतोरणाः नानामृगगणाकीर्णाम् नानामृगगणाकीर्णाम् फलैः प्रपतितैर्वृताम् फलैः प्रपतितैर्वृताम् नानामृगगणाकीर्णाम् नानामृगगणाकीर्णाम् फलैः प्रपतितैर्वृताम् फलैः प्रपतितैर्वृताम् अशोकवनिकामेव अशोकवनिकामेव प्राविशत् सन्ततद्रुमाम् प्राविशत् सन्ततद्रुमाम् अशोकवनिकामेव अशोकवनिकामेव प्राविशत् सन्ततद्रुमाम् प्राविशत् सन्ततद्रुमाम् नानामृगगणाकीर्णाम् फलैः प्रपतितैर्वृताम्
अशोकवनिकामेव प्राविशत् सन्ततद्रुमाम् अङ्गनाशतमात्रं तु अङ्गनाशतमात्रम् तु तं व्रजन्तम् अनुव्रजन् तं व्रजन्तम् अनुव्रजन् अङ्गनाशतमात्रं तु अङ्गनाशतमात्रम् तु तं व्रजन्तम् अनुव्रजन् तं व्रजन्तम् अनुव्रजन् महेन्द्रमिव पौलस्त्यम् महेन्द्रमिव पौलस्त्यम् देवगन्धर्वयोषितः देवगन्धर्वयोषितः महेन्द्रमिव पौलस्त्यम् महेन्द्रमिव पौलस्त्यम् देवगन्धर्वयोषितः देवगन्धर्वयोषितः अङ्गनाशतमात्रम् तु तं व्रजन्तम् अनुव्रजन् महेन्द्रमिव पौलस्त्यम् देवगन्धर्वयोषितः दीपिका काञ्चनीकाश्चित् दीपिका काञ्चनीकाश्चित् जगृहुस्तत्र योषितः जगृहुस्तत्र योषितः दीपिका काञ्चनीकाश्चित् दीपिका काञ्चनीकाश्चित् जगृहुस्तत्र योषितः जगृहुस्तत्र योषितः बालव्यजनहस्ताश्च बालव्यजनहस्ताश्च कालवृन्तानि चापराः कालवृन्तानि चापराः व्यालव्यजनहस्ताश्च बालव्यजनहस्ताश्च कालवृन्तानि चापराः कालवृन्तानि चापराः दीपिका काञ्चनीकाश्चित् जगृहुस्तत्र योषितः बालव्यजनहस्ताश्च कालवृन्तानि चापराः काञ्चनैरपि भृङ्गारैः काञ्चनैरपि भृङ्गारैः जह्रुः सलिलमग्रतः जघ्रुः सलिलमग्रतः काञ्चनैरपि भृङ्गारैः काञ्चनैरपि भृङ्गारैः जह्रुः सलिलमग्रतः जघ्रुः सलिलमग्रतः मण्डलाग्राभृशीश्चैव मण्डलाग्राभृशीश्चैव गृह्यान्यापृष्ठतो ययुः गृह्णान्यापृष्ठतो ययुः मण्डलाग्राभृशीश्चैव मण्डलाग्राभृशीश्चैव गृह्यान्याः पृष्ठतो ययुः गृह्णान्यापृष्ठतो ययुः काञ्चनैरपि भृङ्गारैः जघृः सलिलमग्रतः मण्डलाग्राभृशीश्चैव गृह्णान्यापृष्ठतो ययुः काचिद्रत्नमयीं स्थालीं काचिद्रत्नमयीं स्थालीं पूर्णां पानस्य भामिनी पूर्णां पानस्य भामिनी काचिद्रत्नमयीं स्थालीं काचिद्रत्नमयीं स्थालीं पूर्णां पानस्य भामिनी पूर्णां पानस्य भामिनी दक्षिणा दक्षिणेनैव दक्षिणा दक्षिणेनैव तदा जग्राह पाणिना तदा जग्राह पाणिना दक्षिणा दक्षिणेनैव दक्षिणा दक्षिणेनैव तदा जग्राह पाणिना तदा जग्राह पाणिना काचिद्रत्नमयी स्थालीं पूर्णां पानस्य भामिनी दक्षिणा दक्षिणेनैव तदा जग्राह पाणिना राजहंस प्रतीकाशम् राजहंस प्रतीकाशम् छत्रं पूर्णशशिप्रभम् छत्रं पूर्णशशिप्रभम् राजहंस प्रतीकाशम् राजहंस प्रतीकाशम् छत्रं पूर्णशशिप्रभम् छत्रं पूर्णशशिप्रभम् सौवर्णदण्डम् अपरा सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो ययौ गृहीत्वा पृष्ठतो ययौ सौवर्णदण्डमपरा सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो ययौ गृहीत्वा पृष्ठतो ययौ राजहंस प्रतीकाशम् छत्रं पूर्णशशिप्रभम् सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो ययौ निद्रामदपरीताक्ष्यः निद्रामदपरीताक्षः रावणस्योत्तमा स्त्रियः रावणस्योत्तमा श्रियः निद्रामदपरीताक्ष्यः निद्रामदपरीताक्षः
रावणस्योत्तमा स्त्रियः रावणस्योत्तमा स्त्रियः अनुजग्मुः पतिं वीरम् अनुजग्मुः पतिं वीरम् घनं विद्युल्लता इव घनं विद्युल्लता इव अनुजग्मुः पतिं वीरम् अनुजग्मुः पतिं वीरम् घनं विद्युल्लता इव घनं विद्युल्लता इव निद्रामदपरीकाक्षः रावणस्योत्तमा स्त्रियः अनुजग्मुः पतिं वीरम् घनं विद्युल्लता इव व्याविद्धहारकेयूराः व्याविद्धहारकेयूराः समामृदितवर्णकाः समामृदितवर्णकाः व्याविद्धहारकेयूराः व्याविद्धहारकेयूराः समामृदितवर्णकाः समामृदितवर्णकाः समागलितकेशान्ताः समागलितकेशान्ताः सस्वेदवदनास्तथा सस्वेदवदनास्तथा समागलितकेशान्ताः समागलितकेशान्ताः सस्वेदवदनास्तथा सस्वेदवदनास्तथा व्याविद्धहारकेयूराः समामृदितवर्णकाः समागलितकेशान्ताः सस्वेदवदनास्तथा घूर्णन्त्यो मदशेषेण गूर्णन्त्यो मदशेषेण निद्रया च शुभाननाः निद्रया च शुभाननाः घूर्णन्त्यो मदशेषेण गूर्णन्त्यो मदशेषेण निद्रया च शुभाननाः निद्रया च शुभाननाः स्वेदक्लिष्टाङ्गकुसुमाः स्वेदक्लिष्टाङ्गकुसुमाः सुमाल्याकुलमूर्धजाः सुमाल्याकुलमूर्धजाः स्वेदक्लिष्टाङ्गकुसुमाः स्वेदक्लिष्टाङ्गकुसुमाः सुमाल्याकुलमूर्धजाः सुमाल्याकुलमूर्धजाः गूर्णन्त्यो मदशेषेण निद्रया च शुभाननाः स्वेदक्लिष्टाङ्गकुसुमाः सुमाल्याकुलमूर्धजाः प्रयान्तं नैऋतपतिम् प्रयान्तं नैऋतपतिम् नार्यो मदिरलोचनाः नार्यो मदिरलोचनाः प्रयान्तं नैऋतपतिम् प्रयान्तं नैऋतपतिम् नार्यो मदिरलोचनाः नार्यो मदिरलोचनाः बहुमाना च कामा च बहुमाना च कामा च प्रिया भार्यास्तमन्वयुः प्रिया भार्यास्तमन्वयुः बहुमाना च कामा च बहुमाना च कामा च प्रिया भार्यास्तमन्वयुः प्रिया भार्यास्तमन्वयुः प्रयान्तं नैऋतपतिम् नार्यो मदिरलोचनाः बहुमाना च कामा च प्रिया भार्यास्तमन्वयुः स च कामपराधीनः स च कामपराधीनः पतिस्तासां महाबलः पतिस्तासां महाबलः स च कामपराधीनः स च कामपराधीनः पतिस्तासां महाबलः पतिस्तासां महाबलः सीतासक्तमना मन्दः सीतासक्तमना मन्दः मदाञ्चितगतिर्बभौ मदाञ्चितगतिर्बभौ सीतासक्तमना मन्दः सीतासक्तमना बन्धः मदाञ्चितगतिर्बभौ मदाञ्चितगतिर्बभौ स च कामपराधीनः पतिस्तासां महाबलः सीतासक्तमना मन्दः मदाञ्चितगतिर्बभौ ततः काञ्चीनिनादं च ततः काञ्चीनिनादं च नूपुराणां च निस्वनम् नूपुराणां च निस्वनम् ततः काञ्चीनिनादं च ततः काञ्चीनिनादं च नूपुराणां च निस्वनम् नूपुराणां च निस्वनम् शुश्राव परमस्त्रीणाम् शुश्राव
शुश्राव परमस्त्रीणाम् स कपिर्मारुतात्मजः स कपिर्मारुतात्मजः शुश्राव परमस्त्रीणाम् शुश्राव परमस्त्रीणाम् स कपिर्मारुतात्मजः स कपिर्मारुतात्मजः ततः काञ्चीनिनादम् च नूपुराणाम् च निस्वनम् शुश्राव परमस्त्रीणाम् स कपिर्मारुतात्मजः